नित्यै जगदाम्बतये नमो नमो रुद्राय कपालिने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो गोविन्दाय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वायुवस्कृतौषधीनां पतये नमो नमो उच्चैर्घोषाय चन्द्रयते पत्नीनां पतये नमो नमो कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिनीनां पतये नमो नमः प्रकुलाय निषङ्गिणे स्त्रीणां पतये नमो नमो निषङ्गिणै श्रुतिमते तस्कराणां पतये नमो नमो विषुमते स्थायूनां पतये नमो नमो निचेरते परिचरायारण्यानां पतये नमो नमः सुगाविद्योतिगागुं सभ्यो पुष्णतां पतये नमो नमो श्रीमद्यो रक्तं चरभ्यः प्रकृन्तानां पतये नमो नमो नीशिने गिरिचराय कुरुञ्चानां पतये नमो नमः विष्णुद्योतन्भाविभ्यश्च वो नमो नमः आदिभ्यः प्रकृतायेभ्यश्च वो नमो नमः आयस्यभ्यो विश्वभ्यश्च वो नमो नमो अस्मभ्योऽभ्यश्च वो नमो नमः आसीनेभ्यश्च यामेभ्यश्च वो नमो नमः स्वपर्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः समाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमस्कारादिनीयो विद्यन्तेभ्यश्च वो नमो नमः पुगणाभ्यस्त्रिगुम्भरीभ्यश्च वो नमो नमः विश्वेभ्यो वृत्सपतिभ्यश्च वो नमो नमः रागेभ्यो रागपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्याक्षुल्लकेभ्यश्च वो नमो नमः रतिभ्यो रतेभ्यश्च वो नमो नमः रतेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः उद्दिष्टेभ्यो निषादेभ्यश्च वो नमो नमः कृभ्यो ब्रह्मकृभ्यश्च वो नमो नमो मृगेभ्यश्च वो नमो नमः स्वभ्यश्च वो नमः नमो शिवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः अपर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतमन्मने च नमो गिरिशाय च शिपिविष्टाय च नमो वीरष्टमाय च शमते च नमो रसाय च वामनाय च नमो हृदे च वशीयसे च नमो वृद्धाय च संवृद्मये च नमो अग्र्याय च प्रथमाय च नमः आश्रये च जिहाय च नमः शीघ्राय च शीघ्राय च नमः पूर्ण्याय च वस्मभ्याय च नमः श्लोकस्याय च द्वितीयाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सोऽध्याय च प्रतिष्ठ्याय च नमो याव्याय च क्षेम्याय च नमः पूर्वयाय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो पुण्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च सुरथाय च नमः शूराय च विन्दते च नमो वर्विणे च वरूधिने च नमो निर्विणे च कवचिने च नमः स्तुताय च स्तुतसेनाय च नमो दुर्गाय च धनन्याय
दृष्टाय च नमो दृष्टवे च प्रभुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च श्रीमते च नमस्ते च वेदादिदिने च नमस्वायुधाय च सुरन्धरे च सूर्याय च पथ्याय च नमः कार्याय च नीत्याय च नमः सूर्याय च रस्याय च नमो नाद्याय च वैशन्ताय च नमः गोप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च कप्याय च नमो वाक्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुद्राय च नमः सिंहाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अग्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमस्कम्भवे च मयोभवे च नमस्कन्धराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेभ्याय च सूर्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आकार्याय च नाट्याय च नमः सृष्ट्याय च तेन्द्राय च नमः स्थिरत्याय च प्रभाग्याय च ब्रह्मनिरण्याय च प्रपत्याय च नमः एवं शिवाय च क्षयराय च नमः प्रवर्तिने च पुलस्तये च गोष्ठ्याय च कृत्याय च नमः कल्प्याय च केत्याय च नमः कार्याय च नमः प्रलयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः सुष्ट्याय च हरित्याय च नमो लोक्याय च तप्याय च नमः पूर्व्याय च सूर्याय च नमः कर्ण्याय च पर्णसद्याय च नमो अग्रमाणाय च विघ्नते च नमः किरते च प्रकिरते च नमो वर्किरेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्मकेभ्यो नमः आयुर्मकेभ्यो नमः आमीवर्केभ्यः द्रावे अन्धसस्पते परिष्ठन्नीललोहिता येषां पुरुषाणां येषां पशूनां मादेवारोमो येषां किञ्चनाभवतु या ते रुद्रशिवा तनो शिवा विष्णुवाहवेशजी शिवा रुद्रस्य वेशजी तया नो प्रजीवसे इमागुं रुद्राय तमसे कपर्दिने शयद्वीराय प्रबलामहे मतिम् यज्ञानश्रवसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् मनातुरम् प्रणामो रुद्रो नमो बृहस्पति क्षयद्वीराय नमसा श्रीमते यच्छञ्चयोश्च मनुरायते पिता तस्यामतमरुद्रप्रणीतौ मानो महाग्रमुखमानो अट्पटं मानकुक्षन्तमुखमानकुक्षितम् मानो बलीत्पितरं मोदमातरं प्रियामानस्वरूपरुद्रैषः मानस्तोकेन ये मान आयुष्मानो घोषमानो अस्ये श्रीषः लीलान्मानो रुद्रमानितो बलीर्हविष्वन्तो नमसा विधेमते आराध्ये गोघ्नमुखपूरुषग्ने क्षयद्वीराय सुन्दमस्मे ते अस्तु रक्षा च नो अधिपते भोगराजन शर्म यच्छद्विपरः स्तुतिश्रुतं रत्नसमयुवानं मृगन्नभीममुपहर्तुमुग्रम् मृडाजरित्रे रुद्रस्तमानो अन्यन्ते अस्मन्निवरन्तु सेनाः परिणो द्वेषस्य हेतुर्नक्तुपरिद्वेषस्य दुर्मतिरकायोः नवस्तिरामगवद्भ्यश्च विश्वमीध्वस्तोकाय तनयाय वीरुष्टमशिवतमशिवो नः सुमनामव परमे वृषभायुधन्विताय वृत्तिमसानमाचरविनाकं विप्रदागये विगिरिरविलोकितनमस्ते अस्तु भगवः यास्ते सहस्रकं भेतयोऽन्यमस्मन्निवन्दुताः सहस्राणि सहस्रता बाहुवोस्तमहेनयः तासामीशानो भगवः पराचीनामुपाकृते सहस्राणि सहस्रशो ये रुद्रा अभिभूयाः ते
ఏషాగం సహస్రయోజనే వదన్మాని కన్మసి అస్మిన్ మహత్కర్మణే దక్షేవాహి నీలగిరివాసి నికందా సర్వాపలక్షమాచరా నీలగిరివాసి నికందా రుద్రా పునఃశిరా ये वृक्षेषु सस्मिञ्जरा नीलग्रीवायोगिना ये भूतानां विषयासक्तवर्तिनः ये अन्येषु विविधेषु विपतो जनाः ये पदां पतिरक्षयैनवृताय विदः ये देवानि प्रचरन्ति शिवामनोनिषङ्गिणः ये एतावन्तस्य भूयापुंसस्य दिशो रुद्रागस्ते ఏషాగం సహస్రయోజనే వదన్మాని కన్మసి నమో రుద్రేభ్యో ఏ పృథివ్యాం ఏ పరిక్షేతే దివ్యేషాం బ్రహ్మావో లక్ష్మీసమసేభ్యో దశప్రాయే దశదక్షిణా చ ప్రదీపేంద్రసూరీజే ప్రసోద్వాస్తేభ్యో నమస్తే నో మహేందుతే విష్ణో యశ్చ నో స్థితం భోజం తే దదామి त्रयम्बकं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नयो अक्षयेवोषधि यो रुद्रो विशाखोऽग्रे तस्मै रुद्राय नमोऽस्तु तमोषियस्विषुस्तन्वायो विश्वस्य क्षेदिवे जगस्य यक्षादेशो मनसाय रुद्रं नमो भगवते अयं मे भगवान् मे भगवत्तरः अयं मे विश्वमे शिवादिनः ये सहस्रमयुगं वाचाभृत्यो मत्याय हन्तवे आर्यनिकृष्य माया सदामहे मृत्युहे स्वाहा ओम नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानामुद्रतिरसुरमाविशान्तकः सेनानेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिव ओम शांति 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 कृष्णश्च मे पंचच मे सप्तच मे नवच मे एकादश मे पंचदश मे सप्तदश मे नवदश मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुर्दशश्च मे अष्टौच मे द्वादशश्च मे षोडशश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे पादश्च भुवनश्चाधिपतिश्च बृहस्पतिरुत्थामदानि शकुंसि षड्विश्वे देवास्तु पृथिवीमा कर्मामादिगुंसे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्त्वं मा देवा वन्दु शोभायेति धर्मो महन्तु ॐ शान्ति शान्ति शान्तिः ओम सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् सभूमिं विश्वतो वृत्वा अत्यधिष्ठत्तशाङ्कुरं पुरुष एवैवं सर्वं यद्भूतं यच्च भव्यं भूतामृतत्वस्येषाः यदन्नेनाभिरोहति एतावानस्य महिमा अतो जयायास्य पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्भवै पुरुषः
आलोस्येहाभवात्पुरः ततो विश्वं व्यक्रामत् शासनासनेमहि तस्मात् विराजताम् विराजो अभिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्याधिराज्यम् ग्रीष्मैव शरद्भिः सप्तास्यासन् परितयः त्रिसप्तसमितकृताः देवा यज्ञं तन्वाना अभद्रं पुरुषं पशुं तयज्ञं परिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा यजन्त साध्याविषयश्चये तस्मात् यज्ञात् सर्वभूतः संहृतं वृषभाज्यं पशुकस्ताविश्चक्रे वायव्यात् आरण्यान् ग्राम्याश्चये तस्मात् यज्ञात् सर्वभूतः वृषसावायज्ञे छन्दागुंसि जज्ञे तस्मात् यजुस्तस्मादजायताम् तस्मादश्वाजायताम् एकेजो भयानतः गावो भजज्ञे तस्मात् जाता अजावयः यत्पुरुषं व्यदुः कविताव्यकल्पयन् मुकुलं किमस्य कौ काभूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः पूर्वोदनस्य यद्वैश्यः तद्व्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणान् वायुरजायत नाभ्या आसीदन्तरिक्षम् शेषोऽद्यौ समवर्तत पद्भ्यां भूमिर्ऋषश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहनेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्वरूपाणे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्यदास्ते दाता पुरुषाद्यमुराचारः शक्रः प्रविद्वान् विकसितस्य सतः त्वमेवं विद्वान् अमृतः भवति नान्यः पन्थान्ययुज्यते यज्ञेन यज्ञमयतन्देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्य सम्भूतः पृथिव्यैव साच्यं विश्वकर्मणः समवर्ततादि तस्मत्पश्चाद्विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृतः भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति लभते मन्त्रः अजायमानो भवति तस्य देवाः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवाः वेदं ब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवाः संवशे ह्रीष्यते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं महिषाणाम् अमुं महिषाणाम् सर्वं महिषाणाम्
तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगातु भेषजम् शर्मोऽस्तु द्विपदे शं चतुष्पदे ॐ शान्तिः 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 सुमवामसो महराजि यतोऽन्यभाति वेदः सरः परिषदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः रामग्निवर्णां तपसा ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पालयामभ्यो अस्मान् स्वस्ति विरति दुर्गाणि विश्वाः ऊर्ध्वपृथ्वी बहुलान पूर्वी भवालोकाय कन्याय संयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्नः वातुरितादिपर्षि अग्रे अत्रिवन्मनसा गृहामो अस्माकं भोज्यविराटूनाम् प्रजलाचिरपुं सहमानमुद्रमग्निकुम्भुवेम परमात् सहस्रात् सरः परिषदति दुर्गाणि विश्वाक्षरः देवो अभिदुरितात्यग्निः प्रत्योषितमेभ्यो अध्वरेषु सहस्रहो दानव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायस्व गोवेद्युष्टवैद्यो निषिक्तं तवेन विश्वारसंजयेन नागस्य पृष्ठमपि संवसारो वैष्णवी लोकशमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ शान्तिः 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 सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्वमान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो अघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो सदाशिवो नमो हिरण्यवाहने हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये नमोऽपतये उमापतये पशुपतये नमो नमः ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमः ॐ सर्वोह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु रुद्राय चित्रं बहुधा जातं जायमानं चेत् सर्वोह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु रुद्राय प्रचेतसे वीडुष्टमाय तव्यसे भोजे वशन्तमरुकृते सर्वोह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु ॐ शान्तिः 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 भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्ट्वांसस्वरूपिः यशेम देवैर्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः
नमो ब्रह्मणे नमोऽस्मभ्ये नमः पृथिव्यै नमः ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्ति शान्ति शान्तिः नमो वाचे राजोदिताय चारुदितास्यै वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो मामानुषयो मन्त्रकृतो मन्त्रपते पराधुर्माहृषे मन्त्रकृतो मन्त्रपते पराधां वैश्वदेवीं वाचमुद्यासकं शिवामतस्तां दृष्टां शर्म देव्यौ शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापादो मृत्योर्मापादं प्राणापादो नामाराधिष्ठं मधुधनिष्ये मधुधनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमते देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवाः शोभायै पितरो वदन्तु ॐ शान्ति शान्ति शान्तिः नो वातः पवतां मातरिश्वासं नस्तपतु सूर्यः आनिशं भवन्तु नश्यतुं शमुशानो युज्यदृशमादित्य उदेवनः शिवानश्यन्तमासवसुरटीकासरस्वती मातेन व्योमसन्दृशे इडायैवास्त्वसि वास्तु मध्वास्तु मन्तो भूयास्महावास्तोऽस्मह्यवास्तु स्वभूयाद्योऽस्मान् द्वेष्टियं च वयं विष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्मः प्रतिष्ठायाचिस्मभ्य प्रतिष्ठस्व भूयाद्योऽस्मान् द्वेष्टियं च वयं विष्मः आवातवाहि भेषजं विवातवाहि यद्रपः त्वं हि विश्वभेषजो देवानां दूतवीयसे द्वाविमौ वातौ वातमासिन्धो रापरावतः दक्षं मे अन्यथा वातुपरान्यो वातु यद्रपः यतो वातते गृहे व्रतस्य निगृहीतः ततो नो देहि जीवसे ततो नो देहि भेषजं ततो नो महाभावातु भेषजं शम्भोर्मयो पूर्णो हृदे प्रणआयोगं शितारिषत् इन्द्रस्य बृहोसितं त्वा प्रपद्ये सगुस्वाश्वः सहयन्ते अस्तितेन भूः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः सुवः प्रपद्ये वायुं प्रपद्ये नार्तां देवतां प्रपद्ये अस्माणमाकणं प्रपद्ये प्रजापतेर्ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अंतरिक्षं अपूर्वन्तरं बृहदग्नयः पर्वताश्च ययावातः स्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्तिमानसानि प्राणापानो मृत्योर्मापानं प्राणापानो मामाशिष्टं मयि भेदां मयि प्रजां मयि अग्निस्तेजो ददातु मयि भेदां मयि प्रजां मयि इन्द्रियं ददातु मयि भेदां मयि प्रजां मयि सूर्यो राजो ददातु द्युतिरक्तभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहंत्यामरितिः सिन्धुं पृथिवीमुतयोः कयानश्चित्रः भुवधूती सदा पृथः सखाः कयाशचिष्टया वृता कस्त्वा सत्यो मदानां मधुहिष्ठो मत्सदं दसः दृढाचिदारुजे वसु अभीषुणः सखीनामभिता चरित्रोणां शतं भवास्योतिभिः
वयस्सुवर्णा उपसेदुरिन्द्रं प्रियमेधार्षयो नागमाः अवद्वान्तमूर्निपूर्तिचक्षुर्मुग्धस्मान् विधयेव बद्धान् शन्नो देवीरभिष्टय आपो भवन्तु पीतये शय्यो रविश्रवन्तु नः ईशानावार्याणां शयन्तीश्चर्षणीनाम् अपोयाचामि देशजम् सुमित्रा न आवघोषदयः सन्तु दुर्मित्रास्तस्मै भूया सूर्योऽस्मान् वेष्टिनं च वयं विष्मः आपोहिष्टामयो भवस्तान ऊर्जे दधातनान् महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मारङ्गमामभो यस्य क्षयाय जिन्वथाम् आवो जनयथाजनः पृथिवी शान्ता साग्निना शान्ता सामे शान्ता शुचगुं शमयतु अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयतु यौ शान्ता सादित्येन शान्ता सामे शान्ता शुचगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौ शान्तिर्वान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरावः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौ शान्तिरजा शान्तिरश्वः शान्तिर्पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिर्शान्तिरेव शान्तिर्शान्तिर्मेऽस्तु शान्तिः तयाहं शान्त्या सर्वशान्त्या मह्यं विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मेऽस्तु शान्तिः ये श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तु मनोत्तिष्ठन्तु मामातु श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा धर्मश्चैतानि शिशुः उदायुषा स्वायुषो दोषहीनागुं रसेनो पर्जन्यस्य सुष्मेनो दस्ताममृतागुं अनो तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदशतं जीवेम शरदशतं नन्दाम शरदशतं मोदाम शरदशतं भवाम शरदशतं शृणवाम शरदशतं प्रब्रवाम शरदशतमजीतास्याम शरदशतं चोक्षसूर्यं दृशे यमुदगान् महतोर्णवान् विभ्राजमानस्वरिरस्य मध्याह्नमानुषभो लोहिताक्षः सूर्योऽपि पश्चिन्मनसा पुनादो ब्रह्मणश्चोदन्यसि ब्रह्मण आनीतो ब्रह्मण आदनमसि कारितेयं पृथिवी ब्रह्मण अहीहारितमेनेन महदन्तरिक्षं दिवं दाधारपृथिवीं सदेवां यदहं वेद तदहं धारयामि मामद्वेदोऽधिविश्वसत् मेघामनीषे माविशतागुं समीचे भूतस्य भव्यस्यामरुद्रे सर्वमायुरयाणि सर्वमायुरयाणि आविर्वीर्यतो न पूर्णमाप्याये अग्रिमो वर्धमानः यास्तोऽद्यो महिमोऽत्राग्रासि भूयिष्ठभाजो महते स्याम ब्रह्म प्रवादिष्मतं नो माहासीत् ॐ शान्ति शान्ति शान्तिः संसारिजाविषाप्रजामायुगनं च ॐ शान्ति शान्ति शान्तिः स्वच्छयोगाग्निमे गातुयज्ञाय गातुयज्ञपदे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु देशं शन्नो अस्तुत्रिमते चतुष्पदे ॐ शान्ति शान्ति शान्तिः शन्नो मित्रस्यं वरुणः
शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ओम शांति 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 शन्नो मित्रस्य वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामवीत् तद्भक्तारमवीत् आवीन् माम् आवीन् भक्तारम् ओम शांति शांति शांतिः सहनवतु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति शांतिः सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति शांतिः सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 क्षाम्यास्यामः वर्णस्वरः मात्रापदं सामसन्धानः इत्युक्तस्येक्षास्यामः सह नो यशः सह नो ब्रह्मवर्चसम् अधादस्वगुंहिताया उपनिषदं यास्यामः पंचस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मं तामहासगुंहिता विद्याचक्षसे अधादिलोकं पृथिवी पूर्वरूपं द्यौरुत्तररूपम् आकाशसन्धिः वायुस्सन्धानम् इत्यदिलोकम् अगाधिज्योतिषम् अग्निः पूर्वरूपम् आदित्यमुत्तररूपम् आवस्सन्धिः वैद्युतस्सन्धानम् इत्यदिज्योतिषम् अगाधिविद्यम् आचार्यः पूर्वरूपम् अन्तेवास्युत्तररूपम् विद्यासन्धिः प्रवचनं सन्धानम् इत्यदिविद्यम् अथादिप्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननं सन्धानम् इत्यदिप्रजम् अदाध्यात्मम् अदाहनुः पूर्वरूपम् उत्तरानुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति महासंहिताः यदेवमेतामहासंहितां व्याख्याता वेदां सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यच्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतावाप्सं बभूव समेन्द्रो भेदया स्पृणोतु
अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवं ब्रह्मणः कोशोऽसि मेधया विहितः श्रुतं मे गोपाय आवहन्ति विद्वान्ना कुर्वाणाचीरमात्मनः वासांसिमहगावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह गोमशां पशुभिः सहस्राः आवायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा श्रमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशोजनेशानि स्वाहा श्रेयां वस्य सोसानि स्वाहा पन्त्वा भगप्रविशानि स्वाहा समाभग प्रविश स्वाहा तस्मिन् सहस्रशाखे निभगाहन्वयुजे स्वाहा यदा बभ्रवतायन्ति यदा मासाहर्जुनम् एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभारि प्रमापद्यस्मान् भूर्भुवः सुवरिदिवा एतास्तिस्रो व्याहृतयः तासामस्मैतां चतुर्थीं महाजमस्य प्रवेदयते महदिति तद्ब्रह्मा स आत्मा अंगान्या देवता भूरिदिवा अयं लोकः भुवनित्यन्तरिक्षं सुवरित्यसो लोकः महदित्यादित्यः आदित्येन वावसरते लोका महीयन्ते भूरिदिवा अग्निः भुवनिर्वायुः सुवरित्यादित्यः महदिति चन्द्रमाः चन्द्रमसा वावसर्वाणि ज्योतिषि महीयन्ते भूरिदिवा ऋचः भुवनिति सर्वाणि सुवरिति रजोगुंषि महदिति ब्रह्म ब्रह्मणा वावसर्ते वेदा महीयन्ते भूरिति वै प्राणः भुवनित्यपानः सुवरिति व्यानः महदित्यन्नम् अन्नेन वावसर्ते प्राणा महीयन्ते आवाहेताश्चतस्रश्चतुर्धा चतस्रश्चतुस्रो व्याहृतयः आयो वेद स वेद ब्रह्म सर्वे स्मै देवा परिमावहन्ति स्वयमेषोऽन्तरहृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एषस्तन इवावलम्बते स्वेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते व्यवोप्यशीर्षकपाले भूरित्यग्नौ प्रतिष्ठते भुवनिति वायो सुवरित्यादित्ये महदिति ब्रह्मणि आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राणानामं मन आनन्दं शान्तिसमृद्धमृतम् इति प्राचीन योग्योपास्मन् पृथिव्यन्तरिक्षं द्योर्दिशो वान्तरदिशाः
अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अताध्यात्मम् प्राणो ज्ञानोपान उदानः समानः चक्षुश्रोत्रं मनोभात्वक् चर्ममागुंसग्रस्नास्तिमज्जाम् एतदधिविधाय ऋषिर्वोचते पान्तं वादितं सर्वम् पान्तेनैव पान्तकृष्णोतीति ओमिति ब्रह्मा ओमिति सर्वम् ओमित्येतदनुकृतिः स्मवा अप्योश्रावयेत्याश्रावयन्ते ओमिति सामानि गायन्ते ओगुंशोमिति शस्त्राणि शगुंसन्ति ओमित्यध्वर्युः प्रतिघरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्ष्यन्नाह ब्रह्मोपाप्नुवानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च अग्नश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथियश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचारात् तपयैरहो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने नाको मोमुद्गल्यः तद्धि तपस्तद्धितवः अहं वृक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्मृतमस्मि द्रविणं सवच्चसां सुमेधामृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनम् वेदमनोच्याचार्यं देवासिनमनुशास्ति सत्यं वद धर्मं चर स्वाध्यायान्ना प्रियं धर्मानित्यप्रजातं त्वं माव्यवच्छेत्सि सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्येन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवपितृकार्याभ्यां न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव याज्ञनवद्यानि कर्माणि तानि सेवितव्यानि नो विकराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो विकराणि एके चास्मश्रेयागुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यं श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् धिया देयम् धिया देयम् संविदा देयम् अथ ये कर्म विचिकित्सा वा वृत्त विचिकित्सा स्यात् एकत्र ब्राह्मणाः संहर्षिणः युक्ताः युक्ताः अलोक्षा धर्मकामास्युः
यथा ते तत्र वर्तेरन् तथा तत्र वर्तेताः अकार्याख्यादेषु तत्र ब्राह्मणाः संहर्षिणः युक्ता युक्ता अलोक्षा धर्मकर्मणः यथा ते तथा तेषु वर्तेताः एष उपदेशः एष वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शन्नो मित्रस्यं वरुणः शन्नो भवत्पर्यमा शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं धृतमवादिशं सत्यमवादिशं तन्मामावीद् तद्भक्तारमावीद् आवीन्माम् आवेद् भक्तारम् ॐ शान्ति शान्ति शान्तिः अन्नविन्द्यात् प्राणो वा तद्रतं प्राणो वा अन्नं शरीरमन्नादं प्राणे शरीरं प्रतिष्ठितं शरीरे प्राणः प्रतिष्ठितः सदेदन्नमन्ये प्रतिष्ठितं स य एतमदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नन्न परिचक्षीत तद्व्रतम् आपो वा अन्नं ज्योतिरन्नादम् अप्सु ज्योतिः प्रतिष्ठितं ज्योतिष्यापः प्रतिष्ठतः तदेतदन्नमन्ये प्रतिष्ठितं स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नं बहुकुर्वीत तद्व्रतं पृथिवी वा अन्नम् आकाशोन्नादः पृथिव्यामाकाशः प्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता तदेतदन्नमन्ये प्रतिष्ठितं स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः पार्वती बदले शिवाय ओम नमः शिवाय निष्ठायां वामदेवाय अन्येन स्नानं समर्पयामि स्नानान्ते शुद्धाग्निं समर्पयामि ज्येष्ठाय नमो नमः ज्येष्ठाय नमः वस्त्रयुग्मं समर्पयामि श्रेष्ठाय नमः उपवेदं समर्पयामि रुद्राय नमः समर्पयामि कालाय नमः गन्धान्धारयामि कालाय नमः गन्धान्धारयामि कालविकरणाय नमो नमः अक्षतान् समर्पयामि बालविकरणाय नमो नमः
पुष्पं समर्पयामि बालविकरणाय नमो नमः पुष्पाणि समर्पयामि Please kindly follow everybody. Om Namah Shivaya after me. Om Shivaya Namaha. Om Namah Shivaya. Maheshwaraya Namaha. Om Namah Shivaya. Om Shambhave Namaha. Om Namah Shivaya. Shishekharaya Namaha. Om Namah Shivaya. Vamadevaya Namaha. Om Namah Shivaya. Virupakshaya Namaha. Om Namah Shivaya. Kapardine Namaha. Om Namah Shivaya. Neelalohitaya Namaha. Om Namah Shivaya. Shankaraya Namaha. Om Namah Shivaya. Shulapanine Namaha. Om Namah Shivaya. Khatwangine Namaha. Om Namah Shivaya. Vishnu Vallabhaya Namaha. Om Namah Shivaya. Shivivistaya Namaha. Om Namah Shivaya. Ambikanathaya Namaha. Om Namah Shivaya. Shrikantaya Namaha. Om Namah Shivaya. Bhaktavatsalaaya Namaha. Om Namah Shivaya. Bhavaya Namaha. Om Namah Shivaya. Sarvaya Namaha. Om Namah Shivaya. Trilokeshaya Namaha. Om Namah Shivaya. Siddhikantaya Namaha. Om Namah Shivaya. Shivapriyaya Namaha. Om Namah Shivaya. Ugraya Namaha. Om Namah Shivaya. Kapaline Namaha. Om Namah Shivaya. Kamalahe Namaha. Om Namah Shivaya. Andhakasura-sudanaya Namaha. Om Namah Shivaya. Gangadharaya Namaha. Om Namah Shivaya. Laladakshaya Namaha. Om Namah Shivaya. Kalakalaya Namaha. Om Namah Shivaya. Kripanidhaye Namaha. Om Namah Shivaya. Demaya Namaha. Om Namah Shivaya. Parashuhastaya Namaha. Om Namah Shivaya. Kripanine Namaha. Om Namah Shivaya. Jatadharaya Namaha. Om Namah Shivaya. Kailasavasine Namaha. Om Namah Shivaya. Kavachine Namaha. Om Namah Shivaya. Kaduraya Namaha. Om Namah Shivaya. Tripurantakaya Namaha. Om Namah Shivaya. Prashankaya Namaha. Om Namah Shivaya. Vrishabharudhaya Namaha. Om Namah Shivaya. Asmodhulita Vigrahaya Namaha. Om Namah Shivaya. Samapriyaya Namaha. Om Namah Shivaya. Paramayaya Namaha. Om Namah Shivaya. Trayimurtaye Namaha. Om Namah Shivaya. Anishwaraya Namaha. Om Namah Shivaya. Sarvajnaya Namaha. Om Namah Shivaya. Paramatmane Namaha. Om Namah Shivaya. Somasuryagnilochanaya Namaha. Om Namah Shivaya. Brahmavishe Namaha. Om Namah Shivaya. Yajnamayaya Namaha. Om Namah Shivaya. Somaya Namaha. Om Namah Shivaya. Panchavakraya Namaha. Om Namah Shivaya. Sadashivaya Namaha. Om Namah Shivaya. Vishveshwaraya Namaha. Om Namah Shivaya. Veerabhadraya Namaha. Om Namah Shivaya. Gananathaya Namaha. Om Namah Shivaya. Prajapataye Namaha. Om Namah Shivaya. Hiranyaretase Namaha. Om Namah Shivaya. Durdharshaya Namaha. Om Namah Shivaya. Girishaya Namaha. Om Namah Shivaya. Girishaya Namaha. Om Namah Shivaya.
नायकाय नमः ओम नमः शिवाय भुजंगभूषणाय नमः ओम नमः शिवाय खड्गाय नमः ओम नमः शिवाय गिरिधन्विने नमः ओम नमः शिवाय गिरिप्रियाय नमः ओम नमः शिवाय कृत्तिवाससे नमः ओम नमः शिवाय पुरारातये नमः ओम नमः शिवाय भगवते नमः ओम नमः शिवाय प्रमदाधिपाय नमः ओम नमः शिवाय मृत्युंजयाय नमः ओम नमः शिवाय सूक्ष्मतनवे नमः ओम नमः शिवाय जगद्व्यापिने नमः ओम नमः शिवाय जगद्गुरवे नमः ओम नमः शिवाय व्योमकेशाय नमः ओम नमः शिवाय महासेन जनकाय नमः ओम नमः शिवाय चारु विक्रमाय नमः ओम नमः शिवाय रुद्राय नमः ओम नमः शिवाय भूतपतये नमः ओम नमः शिवाय स्थानवे नमः ओम नमः शिवाय अहिर्बुद्धियाय नमः ओम नमः शिवाय दिगंबराय नमः ओम नमः शिवाय अष्टमूर्तये नमः ओम नमः शिवाय अनेकात्मने नमः ओम नमः शिवाय सात्विकाय नमः ओम नमः शिवाय शुद्ध विग्रहाय नमः ओम नमः शिवाय शाश्वताय नमः ओम नमः शिवाय खंडपरशवे नमः ओम नमः शिवाय अजाय नमः ओम नमः शिवाय पाशविमोचकाय नमः ओम नमः शिवाय गरुडाय नमः ओम नमः शिवाय पशुपतये नमः ओम नमः शिवाय देवाय नमः ओम नमः शिवाय महादेवाय नमः ओम नमः शिवाय अव्ययाय नमः ओम नमः शिवाय हरये नमः ओम नमः शिवाय औषधं तभिदे नमः ओम नमः शिवाय अव्यग्राय नमः ओम नमः शिवाय दक्षाध्वरहराय नमः ओम नमः शिवाय हराय नमः ओम नमः शिवाय भगनेत्रभिदे नमः ओम नमः शिवाय ॐ अव्यक्ताय नमः ओम नमः शिवाय सहस्राक्षाय नमः ओम नमः शिवाय सहस्रपदे नमः ओम नमः शिवाय अपवर्गप्रदाय नमः ओम नमः शिवाय अनन्ताय नमः ओम नमः शिवाय तारकाय नमः ओम नमः शिवाय परमेश्वराय नमः ओम नमः शिवाय महाकालेश्वर स्वामी नानाविध परिमल पत्र पुष्प पूजा समर्पयामि शिवार्पणमस्तु।
हर नमः पार्वती पतये ओम यो भाम पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चंद्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति यो वामायतनं वेद अग्निर्वा अपामायतनम् यो अग्निरायतनं वेद आपो वा अग्निरायतनम् य एवं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति यो कामायतनं वेद असवै तपन्नपामायतनम् यो मुष्यतपत आयतनं वेद आपो वा अमुष्यतपत आयतनम् य एवं वेद आयतनवान् भवति चंद्रमा वा आयतनवान् भवति चंद्रमस आयतनं वेद आयतनवान् भवति आपो वै चंद्रमस आयतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान्
भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद आयतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद सुनामं प्रतिष्ठितां वेद प्रत्येव तिष्ठति आयादिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः वेदादौ सुरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः कालिकाम्बासमेत महाकालेश्वर स्वामी महामानन्दयो विमुक्त सुवर्ण दिव्य मंत्र पुष्पं समर्पयामि हरि ओम अग्निमीले पुरोहितं यज्ञस्य देवमद्विजम् आधारं रत्नदातारम् ॐ स्वादिष्टया वदिष्टया पवस्व सोमधारायाम् इन्द्राय पातवे सुतः स्वस्ति ओम ईशेत्वर्ध्येत्वा वायवस्थो वायवस्थ देवो वस्विता प्रार्पयतु श्रेष्ठतमाय कर्मणः आप्यायध्वमग्निया देवभागमूर्जस्वते वयस्वते प्रजापतिरनमेवा अयक्ष्मामापस्तेन ईशतमाघशकुंशो रुद्रस्य हेतुः परिभो वृणक्तु ध्रुवा अस्मिन् गोपतोऽस्याम भक्तेर्यजमानस्य पशून् पाहि हरिः ओम अग्नायाहि कीर्तये गुणानो हव्यदातये निहोदा सत्सि बर्हिषि ओम आहुराजा नामध्वारस्य रुद्रां होतारां सत्यजां रोदासियोः अग्निं पुरा तानयित्रो राजित्ताद् हिरण्यारू पामवा साय कार्नु द्वाङ्गं ओम शन्नो देवी रविश्राय आपो भवन्तु वेदये संयोरभिश्रावन्तु नः ज्याके परिणो नमाश्मानं तन्मन्त्रधि वीडुर्वरीयो रातिरवद्वेषां स्यादुधि वृक्षं यद्गावः परिशिष्टयानानुस्फुरं शरुमर्त्यं त्रियुभं शरुमस्मद्या वयदिद्युमिन्द्र यथाद्यां च पृथिवीं चान्तस्तिष्ठाति तेजानम् एवारोगं च श्रावं चान्तस्तिष्ठतु मुञ्जयितु ओम आनंदो ब्रह्मे दिव्यजानात् आनन्दाद्येव खल्विमानि भूतानि जायन्ति आनन्देन जातानि जीवन्ति आनन्दं प्रयन्त्यभिशं विशन्तीति सैषा भाग्यविवारुणी विद्या परमेव्योमन् प्रतिष्ठिता य एवं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या हरि ओम अनेन महन्यासपूर्वक एकादशवररुद्राभिषेकेन अन्नाभिषेचनेन भगवान् सर्वात्मकः सर्वं श्री कालिकाम्बा समेत महाकालेश्वर स्वामी देवता सुप्रीताः सुप्रसन्नो वरदो भवतु
न्यूनातिरिक्तं सर्वं शुभमस्तु एतत्फलं परमेश्वरार्पणमस्तु यानि कानि पापानि जन्मान्तरकृतानि च तानि कार्यक्रमस्य प्रदक्षिणपदेवते प्रकृष्ट पापनाशाय प्रकृष्ट फलसिद्धये प्रदक्षिणं करोमि त्वां प्रसीद परमेश्वर अन्यथा जनम नास्ति त्वमेव जनम मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर जगदीश्वर प्रदक्षिण नमस्कारान् समर्पयामि वरसा सरसा दृष्ट्या मनसावृत्या अभ्यां कराभ्यां करणाभ्यां प्रणामम् अष्टांगमुच्यते सांब सदाशिवाय महाकालेश्वरस्वामिने नमः साष्टांग नमस्कारान् समर्पयामि अपाराधसहस्राणि क्रियन्त्यः क्षमयादासो विद्वामत्वा क्षमस्व परमेश्वर करचरणकृतं वा कर्म वाक्कायजं वा श्रवणनैनजं वा मानसं वा अपराधं विहितमभिहितं वा सर्वमे क्षमस्व शिव शिव करुणाब्दे महादेव शंभो जय जय करुणाब्दे महादेव शंभो सांब सदाशिवाय नमः अभीष्ट सिद्ध्यर्थे सर्वापराध नमस्कारान् समर्पयामि स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षितवर्जिन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः भूसुराः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदां शतं लोकाः समस्ताः सुखिनो भवन्तु स्वस्ति मंत्रार्थाः सत्याः सफलाः सन्तु अस्मिन् देशे अस्मिन् राष्ट्रे व्याधिचोर भय दुर्भिक्ष अनावृष्टि शान्तिरस्तु सर्वे जनाः सुखिनो भवन्तु देशोऽयं निरपद्रवोऽस्तु। ओम आर्द्रया रुद्रप्रसमाये देवो देवानां प्रतिष्ठिताः अक्षत्रमस्य हरिषा विधेमा मानव प्रजापति जन्मोदविराय देवे रुद्रस्य परिवारस्तु आर्द्रास्य प्रतिष्ठिताः हरिणः ब्रह्मजनानो विराजति स्वाहा अभागितं सर्वदानवाद सत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् आज्ञायनाय विद्महे कुमाराय धीमहि तन्नो दुर्योधनः प्रचोदयात् सत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो दुर्योधनः प्रचोदयात् सत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो दुर्योधनः प्रचोदयात् सत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो दुर्योधनः प्रचोदयात् अग्नो भगवे महाकालेश्वर आनंद कर्पूर मंगल पुष्पेन्द्रयामि नीरायान्ते पुष्पाभ्यो समर्पयामि नमस्करोमि नमः पार्वतीपतये बोलो कालेश्वर भगवान की जय कालिका माता की जय। Please come and read this side. Krishna Vasudeva. Sriram garu rendu babu. వస్తాను. Ragini Shishmata Sriram garu. Ragini. प्रसाद सिद्धिरस्तु समस्त
Haritam